नमस्कारः। सर्वेषां पुनः स्वागतम् अस्ति। इदानीं वयं चतुर्थपाठं पठिष्यामः। इतः पूर्वं शुक्लयजुर्वेदस्य रुद्रसूक्तस्य 14 मन्त्राः अस्माभिः पठिताः। तत्र तेषां मन्त्राणां कः कः अर्थः आसीत्। रुद्रः नमस्कृतः आसीत्। रुद्रात् नानाविधा कामना कृता आसीत्। तत् सकलमपि भवद्भिः ज्ञातं। पुनः एकवारं द्रष्टव्यं तत्। इदानीम् अस्माभिः चतुर्थपाठः पठिष्यते। विदितेषु चतुर्षु वेदेषु अन्यतमो वेदो वर्तते अथर्ववेद इति। अस्य वेदस्य 12 काण्डे 5 सूक्तानि सन्ति। येषु प्रथमं सूक्तम् अस्ति भूमिसूक्तम्। बहुप्रसिद्धम् एतत् भूमिसूक्तं पृथ्वीसूक्त मातृभूमिसूक्तादिपदैः अपि व्यवह्रियते। अस्मिन् सूक्ते 63 मन्त्राः सन्ति, यत्र समेषां भूतानां जननीरूपेण बोधितायाः अस्याः पृथिव्याः विविधवैशिष्ट्यं मातृभूमिं प्रति अस्माकं कर्तव्यं तत्सेवार्थम् अपेक्षितगुणादीनां च वर्णनादिकं च प्रतिपादितं वर्तते। विश्वबन्धुत्वभावनादृष्ट्या पर्यावरणसंरक्षणादिदृष्ट्या उदात्तगुणादिविकासदृष्ट्या च इदं सूक्तम् अत्यन्तं महत्त्वपूर्णं वर्तते। अत्र अस्माभिः अस्य सूक्तस्य प्रारम्भतः 10 मन्त्रा व्याख्येयाः सन्ति। येषु अस्मिन् पाठे अर्थात् अस्मिन् चतुर्थे पाठे आदितः 5 मन्त्राणां क्रमशः व्याख्यानं प्रस्तूयते। तथा हि अस्य भूमिसूक्तस्य प्रथमो मन्त्रो वर्तते सत्यं बृहत् ऋतम् उग्रं दीक्षा तपो ब्रह्मयज्ञः पृथिवीं धारयन्ति। सा नो भूतस्य भव्यस्य पत्न्युरुं लोकं पृथिवी नः क्रीडोतु। इदानीम् अस्य मन्त्रस्य परिचयं प्राप्नुमः। अस्य मन्त्रस्य अथर्वा ऋषिः वर्तते। त्रिष्टुप् छन्दः अस्मिन् मन्त्रे प्रयुक्तं वर्तते। अस्य मन्त्रस्य भूमिः देवता च वर्तते इति बोध्यम्। प्रसङ्गः तत्र के गुणाः पृथिव्या धारणपोषणादिकं कुर्वन्ति। सा पृथिवी अस्माकं कृते किं कुर्यात् तदेतत् सर्वम् अस्मिन् मन्त्रे वर्णितं वर्तते। इदानीम् अस्य मन्त्रस्य अन्वयं पश्यामः। अस्य अन्वयः बृहत् सत्यं ऋतम् उग्रं दीक्षा तपः ब्रह्म यज्ञः पृथिवीं धारयन्ति। सा पृथिवी नः भूतस्य भव्यस्य पत्नी नः उरुं लोकं क्रीडोतु इति। अतः परम् अस्मिन् मन्त्रे यानि पदानि प्रयुक्तानि सन्ति तेषां पदानाम् अर्थं पश्यामः। तत्र बृहत् सत्यम् अस्य अर्थः महती सत्यनिष्ठा। ऋतम् अस्य अर्थः यथार्थज्ञानम्। उग्रम् अस्य अर्थः क्षात्रतेजः पौरुषं वा। तपः अस्य अर्थः तपश्चर्या धर्मानुष्ठानं धर्माद्यनुपालनं वा। दीक्षा अस्य अर्थः दक्षता सर्वेष्वपि कर्मसु कौशलं वा। ब्रह्म अस्य अर्थः ब्रह्मज्ञानं बृहद्ज्ञानं सकलसर्गाद्युपादानकारणरूप सर्वोच्च सत्ता ज्ञानं वा। यज्ञः अस्य अर्थः यजनं दानं त्यागः समर्पणं वा। पृथिवीं
अर्थात वसुंधराम मातृभूमिं राष्ट्रम वा धारयन्ति अर्थात पालयन्ति पोषयन्ति संरक्षन्ति समेधयन्ति वा। सत्सा सा अर्थात सत्यादि श्रेष्ठ गुणपालिता एषा पृथ्वी मातृभूमिः नः अस्माकं भूतस्य अर्थात भूतकालिकस्य भव्यस्य अर्थात भविष्यत् काल संबद्धस्य वर्तमान काल संबद्धस्य च निखिलस्यापि पदार्थस्य पत्नी। पत्नी शब्दस्य अर्थः पालयित्री इति। सा पालयित्री नः अर्थात अस्मभ्यम अथवा अस्माकं समेषां कृते उरुम अर्थात विस्तृतम व्यापकम महांतम वा लोकम अर्थात भूभागम स्थानम वा कृणोतु अर्थात करोतु प्रददातु परिकल्पयतु वा। इत्थम् अस्माभिः पदार्थाः अत्र ज्ञाताः। तदनुसारम् अस्य मन्त्रस्य अर्थः भवति यत् महती सत्यनिष्ठा यथार्थज्ञानं क्षात्रतेजः पौरुषं वा सर्वेष्वपि समुचितकर्मसु कौशलं दक्षता वा तपश्चर्या धर्माद्यनुपालनं वा ब्रह्मज्ञानं यज्ञः अर्थात यजनं दानं त्यागः समर्पणादिकं वा एते उदात्तगुणाः दिव्यगुणाः मातृभूमिं राष्ट्रं वा धारयन्ति अर्थात संवर्धयन्ति पोषयन्ति पालयन्ति सुरक्षन्ति च। एतैः सत्य यथार्थ ज्ञान प्रभृतिभिः दिव्यगुणैः धृता पृथिवी अस्माकं भूतकालसम्बद्धस्य वर्तमानकालसम्बद्धस्य भविष्यत्कालसम्बद्धस्य च सकलस्यापि पदार्थस्य पालनं कुर्वती अस्मभ्यं बृहद् अर्थात व्यापकं महद् वा स्थानं करोतु ददातु वा इति अस्य मन्त्रस्य अर्थो भवति। अस्य मन्त्रस्य अयं भावो वर्तते यत् सत्यादयो ये सद्गुणाः सन्ति तैरेव एषा मातृभूमिः धृता अर्थात पालिता पोषिता संवर्धिता संरक्षिता च भवति। यथा अस्माभिः भोजनादिप्रदानेन पालिता सेविता च गौः स्वदुग्धादिप्रदानेन अस्मान् पालयति अस्मान् सेवते तथैव सत्यादिसद्गुण संरक्षिता एषा मातृभूमिः सकलापेक्षित स्थानादिवस्तु प्रदानेन अस्मान् सर्वानपि जनान् पुत्रवत् पालयति सेवते वा। अतः अस्माभिः सत्यादि दिव्यगुणद्वारा मातृभूमेः सेवा राष्ट्रस्य च सेवा करणीया। यतो हि एषा भूमिः अस्माभिः सेविता सति सकलम् अपि अस्माकं मनोरथं पूरयिष्यति जननीवत् अत्र नास्ति कश्चन संशयः इति। अस्य सूक्तस्य द्वितीयो मन्त्रः वर्तते असंवादं मध्यतो मानवानां यस्या उद्वतः प्रवतः समं बहु नानावीर्या ओषधीर्या बिभर्ति पृथिवी नः प्रथतां राध्यतान्नः। इदानीम् अस्य मन्त्रस्य परिचयं प्राप्नुमः। अस्य मन्त्रस्य अथर्वा ऋषिः भूरिक् त्रिष्टुप् छन्दः भूमिर्देवता च वर्तते इति बोध्यम्। यस्याः मनुष्याणां मध्ये बहुविध वैषम्यसत्त्वेपि समता दृश्यते सा नानादिव्यौषधिविशिष्टा पृथिवी अस्माकं यशो विस्तारयतु इति कामना
अस्मिन् मन्त्रे कृता वर्तते। इदानीम् अस्य मन्त्रस्य अन्वयं पश्यामः। यस्याः मानवानां मध्यतः प्रवतः उद्वतः बहुसमम् असंबाधम्, या पृथिवी नः नानावीर्याः ओषधीः बिभर्ति, नः प्रथतां राध्यताम्। इदानीम् अस्मिन् मन्त्रे यानि पदानि सन्ति तेषां पदानाम् अर्थं विचारयामः। यस्याः अर्थात् पृथिव्याः, यस्याः पृथिव्याः मानवानाम् अर्थात् मननशीलमनुष्याणां मध्यतः अर्थात् मध्ये, प्रवतः उद्वतः अर्थात् नीचतोच्चता सत्त्वेपि, बहु अर्थात् प्रभूतं, समम् अर्थात् समत्वम्, असंबाधम् बाधरहितम् अर्थात् समत्वं मैत्रीभावः ऐक्यं वा बाधरहितं वर्तते यस्याः पृथिव्याः। या पृथिवी मातृभूमिः नः अर्थात् अस्मभ्यम् अस्माकं कृते वा नानावीर्या अर्थात् नाना अनेकानि वीर्याणि रोगनिवारक दिव्य गुणशक्त्यादिरूपाणि यासां यासु वा ताः नानावीर्याः अर्थात् दिव्यगुणसम्पन्नाः सकलरोगनिर्मूलनक्षमाः औषधीः वनस्पत्यादिभैषज्यं बिभर्ति, धारयति, पोषयति, समेधयति वा सा मातृभूमिः नः अर्थात् अस्माकं प्रथताम् अर्थात् कीर्तिं यशो वा राध्यतां, समेध्यताम्, अभिवर्ध्यतां, विस्तार्यतां वा इति। इत्थम् अस्य मन्त्रस्य अर्थः सम्पद्यते यत् यस्याः पृथिव्याः प्राणिशिरोमणीनां मननशीलानां मनुष्याणां मध्ये उच्चता नीचतादिवैषम्यसत्त्वेपि समत्वम् एकत्वं मित्रत्वं च अबाधम् अर्थात् निर्बाधं वर्तते। या च पृथिवी अस्माकं कृते नानावीर्या दिव्यगुणा औषधीर्बिभर्ति, सा पृथिवी अस्माकं कीर्तिं यशो वा विस्तारयतु, साधयतु इति मन्त्रस्य अर्थः। अस्य द्वितीयमन्त्रस्य अयं भावो वर्तते यत् यस्यां मातृभूमौ यस्मिन् राष्ट्रे वा यत् किञ्चित् विषमता सत्त्वेपि समता अक्षुण्णा वर्तते अर्थात् परस्परं द्रोहादिकं नास्ति, अपि तु सौहार्दम् ऐक्यादिकं च वर्तते। तेजः पुष्ट्यादिवर्धिकाः समस्तरोगनिवारणक्षमा दिव्यशक्तिसम्पन्ना वनस्पत्यादय औषधयो विलसन्ति, सा मातृभूमिः राष्ट्रं वा अस्माकं यशोवृद्धौ निमित्तं भवतु अर्थात् एतादृशोत्तमगुणसम्पन्नभूमिद्वारा अस्माकं कीर्तिः विस्तारं प्राप्नोतु इति भावः। अतः परम् अस्य सूक्तस्य तृतीयो मन्त्रः वर्तते यस्यां समुद्र उत सिन्धुरापो यस्यामन्नं कृष्टयः सम्बभूवुः यस्यामिदं जिन्वति प्राणदेजत् सा नो भूमिः पूर्वपेये दधातु। इदानीमस्य मन्त्रस्य परिचयं प्राप्नुमः। अस्य मन्त्रस्य अथर्वा ऋषिः, त्रिष्टुप् छन्दः, भूमिर्देवता च वर्तते इति सर्वं पूर्ववत् बोध्यम्। यस्यां भूमौ समुद्रादयो विलसन्ति, यस्यां भूमौ अन्नकृषकादयो भवन्ति, यस्यां भूमौ प्राणिनो जीवनं यापयन्ति च सा भूमिः अस्मभ्यं समस्तम् ऐश्वर्यं ददातु इति कामना अस्मिन् मन्त्रे कृता वर्तते। इदानीम् अस्य मन्त्रस्य
अन्वयं पश्यामः। यस्यां समुद्रः सिन्धुः उत आपः यस्याम् अन्नं कृष्टयः सम्बभूवुः यस्याम् इदं प्राणत् एजत् जिन्वति सा भूमिः नः पूर्वपेये दधातु इति। इदानीम् अस्मिन् मन्त्रे यानि पदानि समागतानि सन्ति तेषाम् अर्थं विचारयामः। यस्याम् अर्थात् यस्यां भूमौ, समुद्रः अर्थात् सागरो महासागरो वा, सिन्धुः अर्थात् नानाविधो नदो नदी च, उत अर्थात् अपि च, आपः अर्थात् जलानि, जलप्रपात तडागकूपादयः सम्भवन्ति। यस्यां भूमौ अन्नम् अर्थात् अन्न फल शाकादि जीवन साधनम, कृष्टयः अर्थात् कृषक शिल्प कर्म विशारद कलाविद उद्योगशीलादि जनाः, सम्बभूवुः अर्थात् समभवन् सम्भवन्ति च। यस्यां भूमौ इदं सर्वमपि प्राणिमज्जगत् प्राणत् अर्थात् प्राणधारणं कुर्वत् जीवत् वा, एजत् चलद् भ्रमद् संचरद् वा, जिन्वति भवति सा तादृशी जलादि विशिष्टा जीवनाधारभूता भूमिः मातृभूमिः नः अर्थात् अस्मभ्यं अस्माकं कृते वा पूर्वपेये अर्थात् भोगैश्वर्यादिकं दधातु अर्थात् धारयतु पुष्णातु ददातु वा। तदनुसारम् अस्य मन्त्रस्य अर्थः भवति यस्यां भूमौ सागरादिरूपः समुद्रः, नदीनदादिरूपः सिन्धुः, कूपतडागप्रपादिरूपा आपः सम्भवन्ति, यस्यां च भूमौ बहुविधम् अन्नफलशाकादिकं कृषक कलाविद उद्योगशीलादिरूपाः कृष्टयः सम्भवन्ति, यस्यां भूमौ इदं सकलमपि प्राणधारणं कुर्वत् विचरद् भवति भ्रमद् भवति सा भूमिः अस्मभ्यं सकलानपि भोगान् ऐश्वर्यं वा ददातु इति। इत्थम् अस्य मन्त्रस्य अयं भावो वर्तते यत् यस्यां पृथिव्यां जीवनस्य कृषिकर्मादेश्च साधनभूतं सागर महासागर नद नदी तडाग कुल्या प्रपात कूपादि नानाविध जल साधनं समुपलब्धं वर्तते। तेन साधनादिना यस्यां भूमौ नानाविधं प्रभूतम् अन्नं फलं शाकादिकं च समुत्पन्नं भवति, येन जनाः सुखिनः सन्तो निजजीवनं यापयन्ति। यस्यां भूमौ शिल्पकर्म विशारद कृषकादयो निज निज कर्मसु लब्धपाटवः सन्ति, यस्यां भूमौ सर्वेपि प्राणिनः ससुखं विचरन्तो जीवन्ति सुखं चानुभवन्ति, तादृशी सकल जीवन साधन संपन्ना सर्वजीवाधारभूता च भूमिः अस्मभ्यं सदैव उत्तमान् भोग्यपदार्थान् ऐश्वर्यञ्च प्रददातु। अस्यां मातृभूमौ कस्यापि अपेक्षितस्य जीवनसाधनस्य सुखसाधनादिर्वा कदापि कुत्रापि अभावो न भवतु इति। अतः परम् अस्य सूक्तस्य चतुर्थः मन्त्रोऽस्ति यस्याश्चतस्रः प्रदिशः पृथिव्या यस्यामन्नं कृष्टयः सम्बभूवुः या बिभर्ति बहुधा प्राणदेजत् सा नो भूमिर्गोष्वप्यन्ने दधातु। इदानीम् अस्य मन्त्रस्य परिचयं प्राप्नुमः।
पूर्ववत् अस्यापि मन्त्रस्य ऋषिः अथर्वा। त्रिवशाना षट्पदा जगति छन्दः अस्मिन् मन्त्रे। अथ च भूमिर्देवता वर्तते। प्रसङ्गः। यस्या भूमेः दिक्चतुष्टयेऽपि अन्नादिकं जायते, यस्यां कृष्टयः समभवन् सम्भवन्ति च, या नानाप्रकारैः प्राणिनो बिभर्ति, सा भूमिः अस्मासु इव अस्माकं गवादिष्वपि अन्नं दधातु इति कामना अस्मिन् मन्त्रे कृता वर्तते। इदानीम् अस्य मन्त्रस्य अन्वयं पश्यामः। यस्याः पृथिव्याः चतस्रः प्रदिशः अन्नं यस्यां कृष्टयः सम्बभूवुः, या प्राणत् एजत् बहुधा बिभर्ति, सा भूमिः नः गोषु अपि अन्ये दधातु। अस्मिन् मन्त्रे समागतानां पदानाम् अर्थः एवं बोध्यः। यस्याः पृथिव्याः अर्थात् वसुन्धरायाः चतस्रः प्रदिशः अर्थात् चतस्रो दिशः चतस्रो विदिशश्च सन्ति, अथवा एता दिशः अन्नम् अन्नफलशाकादिकम् उत्पादयन्ति, यस्यां भूमौ कृष्टयः स्वस्वकर्मनिष्णाता उद्यमशीलाः शिल्पविशारदाः कृषकादयश्च सम्बभूवुः समभवन् सम्भवन्ति वा। या भूमिः प्राणत् एजत् प्राणधारणं विचरणादिकं च कुर्वत्, नरपश्वादिरूपं वनस्पत्यादिरूपं च जगत् बहुधा अर्थात् अनेक प्रकारैः बिभर्ति, तद्धारणपोषणादिकं च करोति, सा तादृशी सकल जीव जगत धारणपोषणादिकर्त्री भूमिः पृथिवी नः अर्थात् अस्माकं गोषु अर्थात् गवाश्वादिपशुषु अपि अस्मासु च अन्ये अन्नफलाशाकादि जीवनसाधनं ददातु वा। तदनुसारम् अस्य अयम् अर्थः। यस्याः पृथिव्याः चतस्रः प्रदिशः चतस्रो विदिशश्च सन्ति, यत्र अन्नादिकं जायते, यस्यां भूमौ उद्यमशील शिल्पकर्म विशारद कृषकादिरूपाः स्वस्वकर्मसु लब्धकौशलाः कृष्टयः समभवन् अधुना सम्भवन्ति च, या वसुमती प्राणिमत् व्यापारवत् सकलमपि जगत् नानाप्रकारैः बिभर्ति, सा भूमिः अस्मासु अस्माकं गवादिपशुषु च अन्नादिकं दधातु इति। अर्थात् अस्य मन्त्रस्य एष आशयो बोध्यः यत् यस्याः भूमेः सर्वास्वपि दिक्षु नानाविधम् अन्नादिकं जायते, नानाविधाः उद्यम कला विद्या कृषि कर्मादिकुशला जनाः अभवन् भवन्ति च, सर्वेषामपि नर पशु पक्षि वनस्पत्यादीनां प्राणिनां सम्यक् धारणपोषणादिकं च जायते, सा भूमिः अस्मासु इव अस्माकं गवादिपशुषु अपि अन्नादिकं दधातु। अर्थात् अस्मभ्यं धनधान्यादिवत् अन्नादिपरिपुष्टं गवाश्वादिकं चापि ददातु इति भावः। यतो हि वयं पुष्टाः स्याम किन्तु पशवः पुष्टा न स्युः तदापि सौख्यम् नानुभूयते। अतः पशुषु अपि अन्नं जीविकासाधनं ददातु, अस्माकं कृतेपि एषा पृथिवी जीविकासाधनं ददातु इति भावः। अस्य सूक्तस्य पञ्चमो मन्त्रः वर्तते। यस्यां पूर्वे पूर्वजना विचक्रिरे, यस्यां देवा असुरा नभ्यवर्तयन्, गवामश्वानां वयसश्च विष्ठा, भगं वर्चः पृथिवी नो दधातु। इदानीम् अस्य मन्त्रस्य परिचयं प्राप्नुमः। अस्य मन्त्रस्य अथर्वा ऋषिः त्रिवशाना षट्पदा जगति छन्दः भूमिर्देवता च वर्तते इति।
अस्मिन् मन्त्रे पृथिव्याः विविधं वैशिष्ट्यं प्रतिपाद्य ततः भगप्राप्तेः तेजोवाप्तेश्च कामना कृता वर्तते। तावत् अस्य मन्त्रस्य अन्वयं पश्यामः। यस्यां पूर्वे पूर्वजनाः विचक्रिरे, यस्यां देवाः असुरान् अभ्यवर्तयन्, गवाम् अश्वानां वयसश्च विष्ठा, पृथिवी नः भगं वर्चः दधातु। अस्मिन् मन्त्रे यानि पदानि समागतानि सन्ति तेषाम् अर्थविचारो विधीयते अस्माभिः किञ्चित्। यस्याम् अर्थात् यस्यां पृथिव्यां, पूर्वे अस्य अर्थद्वयं, पूर्वकाले अथवा प्राचीनाः, पूर्वजनाः इत्यस्य अर्थः प्राचीनाः, दिव्य तेजो बल सामर्थ्यादि संपन्नाः ऋषिमुनिप्रभृतयः ब्राह्मणक्षत्रियादयश्च जनाः स्वस्वकर्तव्यपालनादिद्वारा विचक्रिरे, अर्थात् पराक्रमं कृतवन्तः। यस्यां पृथिव्यां देवाः, देवशब्दस्य अर्थः सुराः, वीराः, विद्वांसो वा, असुरान् अर्थात् राक्षसान्, आसुरप्रकृतिकान्, दुश्चरितान्, दुष्टान् वा जनान्, अभ्यवर्तयन् अर्थात् युद्धादिपराक्रमद्वारा विजितवन्तः, गवाम् अश्वानां वयसश्च, गवाशु प्रभृति पशूनां पक्षिणां च विष्ठाः विशिष्टं स्थानम् अर्थात् सुखादिप्रदं विशेषेण स्थातुं योग्यं स्थानं वर्तते। सा पृथिवी भूमिः नः अस्मभ्यं भगम् ऐश्वर्यं, वर्चः तेजो, वीर्यं, शौर्यं, विज्ञानं वा दधातु, धारयतु अर्थात् ददातु इति। तदनुसारम् अस्य मन्त्रस्य अयम् अर्थो बोध्यो भवद्भिः यत् यस्यां पृथिव्यां पूर्वम् अस्माकं पूर्वजनाः ऋषिमुनिब्राह्मणक्षत्रियादयः स्वस्वकर्मपालनैकव्रताः स्वकर्मणा पराक्रमं कृतवन्तः, यस्यां देवाः असुरान् विजितवन्तः, गवाम् अश्वानाम् अन्येषां पशुपक्षिप्रभृतीनां च विशिष्टं सुखदं स्थानं वर्तते। सा पृथिवी ऐश्वर्यं दिव्यतेजश्च अस्मभ्यं ददातु। तदनुसारम् अस्य मन्त्रस्य अयं भावो वर्तते यत् यत्र अस्माकं विदितवेदितव्याः ऋषिमुनयः स्वीयदिव्यज्ञानद्वारा ब्राह्मणक्षत्रियवैश्यादयो ज्ञान वीरता वाणिज्य कौशलादिना स्वं स्वं पराक्रमम् अर्थात् सामर्थ्यातिशयं प्रकटितवन्तः सन्ति। देवा अर्थात् वीरा, विद्वांसः, सज्जना वा, असुरान् अर्थात् दुष्टस्वभावान् जनान् विजितवन्तः सन्ति। यत्र नर पशु पक्षी प्रभृतीनां समेषां कृते उत्तमं निवासस्थानं वर्तते, सा पृथिवी अस्मभ्यं समस्तमपि ऐश्वर्यं तेजश्च ददातु। अर्थात् गौरवशालिनः पूर्वजा इव वयमपि यथा स्याम तथा करोतु इति भावः। अस्मिन् मन्त्रे अस्माभिः पञ्चमन्त्राः पठिताः। तत्र सत्यादयो गुणाः पृथिवीं धारयन्ति। पृथिव्यां नानाविधाः समुद्रादिजलाशयाः, नानाविधाः औषधवनस्पत्यादयश्च विलसन्ति। यत्र गवादिजीवानां विशिष्टं निवासस्थानं वर्तते, यत्र पूर्वजाः स्वकर्मणा पराक्रमं दर्शितवन्तः, सा विविधगुणविशिष्टा पृथिवी अस्मभ्यं सकलमपि अन्नादिरूपं जीवनसाधनं ददातु, कोऽप्यभावः न भवतु इति अस्य पाठस्य अभिप्रायः। इत्थम् अयं पाठः
समाप्तिम् एति। अतः परम् अग्रिमे पाठे अवशिष्टा ये पञ्चमन्त्राः सन्ति तान् वयं पठिष्यामः। तावत् सर्वेभ्यः